ॐ श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककारः पातु शीर्षं मे एकारः पातु फालकम् ईकारश्चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञकः हकारः पातु कण्ठं मे सकारः स्कन्ददेशकं ककारो हृदयं पातु हकारो जठरं तदा लकारो नाभिदेशं तु ह्रीङ्कारः पातु गुह्यकम् कामकूटः सदा पातु कटिदेशं ममावतु सकारः पातु चोरुमे ककारः पातु जानुनी लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फकौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातस्तस्य लोकावशं वदा।